रेश्म्याय च नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शंगाय च पशुपते च नमः उग्राय च दूरेवधाय च नमः हंत्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शंभवे च मयस्कराय च नमः शिवाय च सुभद्राय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च उत्तरणाय च कार्याय च राज्याय च नमः शिष्याय च देव्याय च नमः सिरत्याय च प्रभाक्याय च नमः हिरण्याय च प्रपत्याय च नमः किंसलाय च क्षीणाय च नमः कपर्दिने च पुलस्ते च नमः घोष्याय च नृत्याय च नमः सर्व्याय च एक्याय च नमः कार्याय च परेशाय च नमः हृदयाय च निवेश्याय च नमः पाकं सर्व्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमः लोप्याय च लप्याय च नमः ऊर्जाय च सूर्याय च नमः पर्ण्याय च पर्णशेद्याय च नमः उपक्रमाणाय च अभिघ्नदाय च नमः अख्यदुते भ्यो प्रातपतिभ्यश्चो नमो नमो गणेभ्यो गणपतिभ्यश्चो नमो नमो विरूपेभ्यो स्वरूपेभ्यश्चो नमो नमो महाभ्याक्षगर्गेभ्यश्चो नमो नमो रथभ्यो नमो नमो रथेभ्यो रथपतिभ्यश्चो नमो नमः सेनाभ्यश्चो नमो नमः क्षत्रिभ्यश्चो नमो नमः सक्षभ्यो नमो नमः कुलालेभ्यः कर्मालेभ्यश्चो नमो नमः पुष्टेभ्यो शालेभ्यश्चो नमो नमः शुभ्रभ्यश्चो नमो नमो मृगेभ्यश्चो नमो नमः श्वभ्यश्वरिभ्यश्चो नमः शर्वाय पशुपतये नमो नीलग्रीवाय त्रिगण्डाय नमः कवर्धिने ईशाय नमः सहस्राक्षाय नमो ईशाय नमो निष्ठमाय जयशन्ते नमो ह्रस्वाय वामनाय नमो भद्रे प्रसीदे नमो उद्धाय समृद्धने नमो अग्र्याय प्रथमाय नमः शतेयाय नमः शीघ्राय नमो सर्वनीलग्रीवाय भूतानि सृष्टोमर्यादनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय नीलशे नमोऽस्य कृत्वानोऽहं दीर्घो कर्णमः प्रपञ्चतन्वनस्मभ्योराद्योर्भ्याम् राष्ट्रियस्तेषवः पराता भगवो भवा सहस्राक्षिषे श्रीकृष्णानां मुखाशो न स्मना भवा विचन्द्रः कपर्दिनो विशुद्धो बाणवागुणता अनेशवाभरस्य शङ्कतिः या देहे द्रम्यविष्टमहस्ते भगवते धनुः यास्मान् विष्णुरस्वमैक्ष्मया परिभुजा नमस्ते स्वायधा यानादिवाय विष्णुवे भाभ्यां दले नमो बाहुभ्यां नो धन्मने परते धन्मनो हेगरस्नामनर्दविश्वनः श्रीस्तवारे स्मन्धेहिलम् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्याय गोपौरुषे क्षेत्रीराय नमस्मेस्तु अक्षात्मजयोगोभ्राजनश्रमय सत्पुरः सुहेशसङ्गतदैवानं प्रकन्नमेवमात्रमुखम् राजरित्रेरुद्रस्वानो नन्द्यस्मनोमध्यनाः परिणोरुद्रस्य हेतुरन्तवजप्यजस्समुद्रकायो अवस्थिरामवर्धस्वश्वेतस्वधायतनयाय मीढश्रमशोतमशोणस्मरणा परमेक्षाय दग्धाय प्रतिमसानाचर्पिणाकमिदाय इति दग्धाय नमस्ते स्मरः यास्य सहस्रमहृतयोनिमस्मरणोन्दताः सहस्राजास्तबाहुभोस्तपरेभ्यः तासामीशानाभोपराजीनां काम्पि सहस्राजास्तोयेन्द्रादिभूम्याः तेषाकुन्दासयोग्नेव धर्मादिपति अस्मिन् महत्यन्ते अन्तरिक्षे भाभि नीलग्रीवाशिगन्धाः सर्वाधाक्षमाचराः नीलग्रीवाशिगन्धाय वरुद्रापश्यताः हे वृक्षेषस्मिन् नीलग्रीवालोहिताः हे भूतानामधिपतयो शिखासक्तवर्तिनः ये अन्येषु विद्यन्ते पात्रेषु भूतोदनानो हे पदाम्बरक्षाय बुधायुधः हे तीर्थानि प्रचलन्तु शिखासक्तवर्तिनः हे तावन्तशभुजाकुन्दशुचोर्नाविदस्त्रे तेजाकुन्दाश्रयो देवधर्मादिपति मूर्तेभ्यो ये पृथिव्यान्ये दरिक्षये शामन्नपादो वृक्षवस्ते प्रकाशे ज्योतिषेभ्यो नमस्ते नावणेन्दते कृष्णोष्टभवे सुरः शिवो अग्ना विष्णो सदोषसेमावर्धन्तु वाङ्गिरः नैर्वाजेभिराकटम्
एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे भाजश्च प्रसवश्च पिजश्च कल्दश्च सुभश्च मूर्धा च व्यस्तिश्चान्त्याजनुष्टान्त्यश्च भौमनश्च भुवनश्चाधिपतिश्च विराटे बहुर्मनुर्यज्ञनेर्बृहस्पतिरुक्ता मदानि शकुंसि षद्विश्वे देवासु कवाचः पृथिविमातर्मामाहिंसेर्मधुमनिष्ये मधुवक्ष्याम् मधुमदिष्यामि मधुमतीन्द्रे वाचमुद्यासकुंसु श्रूषेण्याः मनुष्येभ्यस्तम् मा देवा शोभाये पितरो न मदन्तु ॐ शान्तिः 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 जातवेदसे सुनवाम सोममराति यतो निदः दिवेदः सनः परिषद च दुर्गाणि विश्वानावेव सिन्धुम् दुरितात्यग्निः तामग्निवर्णाम् तपसा ज्वलन्ते वैरोचनीम् कर्मफलेषु दुष्टाः दुर्गाम् देवीम् शरणमहम् प्रपद्ये सुतरसे नमः अग्ने त्वम् वारयानव्योऽस्मान् स्वस्तिभिरतु दुर्गाणि विश्वाः गोष्ठपृथ्वी बहुलान उर्वे भवातोकायतनया यस्योः विश्वामिनो दुर्गः जातवेदस्यम् धन्यनापादुरितादिपरिषि अग्ने त्रिवर्मणसा गुणानोऽस्माकम् मोऽभ्यविता तनूनाः पुत्रनाचितमुं सहमानमुग्रमकिमोह वेम परमात् सहस्रादु सनःपरिषदुर्गाणि विश्वाक्षामद्देवोऽधिदुरितात्यग्निः प्रज्ञोषिकमेज्योद्भरेषु समाच्यहोतानद्यश्वसति आज्ञेतनुपम् पिप्रे स्वास्मभ्यन्तसौभगमायुधस्व गोभिर्दुष्टमैद्वानिषिक्तन्द्रेन्द्रविष्णोरनुसञ्चरेम नागस्य पुरुषमभिसंवसानो वैष्णवीम् लोकैहमादयन्ता राज्याय विद्महे कन्याकुमारी धीमहि